నారాయణీయం దశకం 87 కుచేలనామా భవతः సతీర్యతాం గతः ససాందీపనీ మందిరే ద్విజः త్వదేకరాగేణ ధనాదినిస్పృహో దినాని నిన్యే ప్రశమీ గృహాశ్రమే సమానశీలాపి తదీయవల్లభా తథైవ నోచిత్తజయం సమేయుషి కదాచిదూచే బత వృత్తిబలబ్దయే రమాపతిः కిం న సఖా నిషేవ్యతే इति ऋतोऽयं प्रियया क्षुधात्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् भविष्य वैकुण्ठमिवापनिवृत्तिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कतयः पुरा कृतं यदिन्धनार्थं गुरुचारचोदितैः अपर्तुवर्षतमदवर्षिकानने त्रपायुषोस्तुस्मात् पृथुकं बलादथा प्रगृह्य मुष्टौ सकृदासिते त्वया कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करुं रुधोदते भक्तेषु भक्तेन समान्वितस्त्वया पुरीं प्रसन्नेकनिशां महासुखं बता परे द्युर्द्रविणं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदि ह्ययाय चिष्यमदास्य दच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नदिः पुनः क्रमादपश्यन् मणिदीपप्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्ट सददर्शवल्लभां सखी परीतां मणिहेमभूषितां बुधोदचत्वत्कर्णां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतं ययौ त्वमेव मा पूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान् नारायण अखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।